अरनत स्तुति चंदा विमला ध्रुव त्रिशतु वृत्ता साहित्य पुरंदर की स्ति राजश्री बल्ला अरमातं तें तंकरण निलयम् वर चैत्यं चैत्यादय सिरी चैत्यं नेत्या क्षिरमोक्षं सिद्धालयनिलयम् अरसंज्ञामस्य परिचयं जिन आज्ञावासल्यजनधनं जन जिज्ञासम् उत्सवकरणं जिनपूजवोसाहरितरणम् जिनसूर्यं मेघा गगनं च अशोकं शोकस्य हरतरुं त्रयलोकश्लोकं जिनवचनं नयनाबाष्पानन्दसुखमयम् उदयादित्यध्वंसतममयम् जिनहंसं सिंहासनहृदयं मनपुष्पं गन्धोजक उगमं च अहिंससत्यं सुख उभयम् अरनाथं राराजितविजयं फलदातं धर्मातपरिचितम् पुरुषार्थं कामातनयनयं परमातं मोक्षार्थविरचितम् अरषड्खण्डाधीश जय जयं वरदातं छत्रयधवलं शशिपूर्णं तीर्थङ्करवदनम् कुशिसम्पूर्णं द्वादशसदनम् अरनातं रत्नत्रयदरणं जिनसेवातं चामरदरणं जिनगानं पुष्पाञ्जलिविनयं चिरचन्द्रार्कं चेतनवलयम् वरचैत्यं वामण्डलवलयं सिरिनृत्यं भूमण्डलनिलयं दरिशैत्यं नीलाम्बरनिलयं चिरसत्यं समेगिरेवलयं चिरसत्यं सेदगिरेवलयम् चिरसत्यों सम्मेदेधिरी वलयं